अध सप्तमोऽध्यायः एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतो बुध प्रीणयन्निव भारत्या विदुर प्रत्यभाषत। विदुर उवाच ब्रह्मं कथं भगवतश्चिन्मात्रस्याविकारिण लीलया चाभियुज्येरन् निर्गुणस्य गुणाक्रिया क्रीडायामुद्यमोर्भस्य कामश्चिक्रीडिशान्यत स्वतस्तृप्तस्य च कथं निवृत्तस्य सदान्यत। अस्राक्षीर्भगवान् विश्वं गुणमयात्ममायया तया संस्थापयत्येतद्भूय प्रत्यभिधास्यते। देशतः कालतो योऽसावस्थाद स्वतोऽन्यत अविलुप्तावबोधात्मा संयुज्येता जया कथम्। भगवानेक एवैष सर्वक्षेत्रेष्वस्थित अमुष्य दुर्भगत्वं वा क्लेशो वा कर्मभिक्कुत। एतस्मिन्मे मनो विद्वन् खिद्यते ज्ञानसङ्कटे तन्नः पराणुत विभो कश्मलं मानसं महत्। श्रीशुक उवाच स इत्थं चोदितक्षत्रा तत्त्वजिज्ञासुना मुनि प्रत्याह भगवच्चित्त स्मयन्निव गतस्मय। मैत्रेय उवाच सेयं भगवतो माया यन्न येन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुत बन्धनम्। यदर्थेन विना मुष्य पुंस आत्मविपर्यय प्रतीयत उपद्रष्टु स्वशिरश्छेदनादिक। यथा जले चन्द्रमस कम्बादिसत्कृतो गुण दृश्यते सन्न विद्रष्टुरात्मनो नात्मनो गुण। स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह। यदेन्द्रियो परामोध द्रष्टात्मनि परे हरौ विलीयन्ते तदा क्लेशा संसुप्तस्येव कृष्णश्च। अशेषसंक्लेशशमं विधत्ते गुणानुवादश्रवणं मुरारे कुतः पुनस्तच्चरणारविन्दपरागसेवारतिरात्मलब्धा। विदुर उवाच संच्छिन्न संक्षयो मह्यं तव सूक्तासिना विभो उभयत्रापि भगवन् मनो मे सम्प्रधावति। साध्वेतदुव्याहृतं विद्वन्नात्ममायायनं हरे आभात्यपार्थं निर्मूलं विश्वमूलं न यद्बहिः। यश्च मूढतमो लोके यश्च बुद्धेः परं गतः तावुभौ सुखमेधेते क्लिश्यत्यन्तरितो जन।
अर्थाभावं विनिश्चित्य प्रदीदस्यापि नात्मन तां चापि युष्मच्चरणसेवयाहं परानुदे यत्सेवया भगवत कूटस्थस्य मधुद्विष रतिरासो भवेत्तीव्र पादयोर्व्यसनार्दन दुरापाह्यल्पतपसस्सेवा वैकुण्ठवत्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दन सृष्ट्वाग्रे महदादीनि सविकाराण्यनुक्रमात् तेभ्यो विराजमुद्धृत्य तमनुप्राविशदु विभु यमाहुराद्यं पुरुषं सहस्राघ्र्युरुबाहुकं यत्र विश्व इमे लोका सविकाशं समासते यस्मिं दशविध प्राण सेन्द्रियार्थेन्द्रियस्त्रिवृ त्वयेरितो यतो वर्णास्तदु विभूतिर्वदस्वन यत्र पुत्रैश्च पौत्रैश्च नप्त्रभे सह गोत्रजै प्रजा विचित्रा कृतय आसन् याभिरिदं ततम् प्रजापतीनां सपतिश्चक्लपे कान् प्रजापति सर्गाश्चैवानुसर्गाश्च मनोन्मन्वन्तराधिपान् एतेषामपि वंशाश्च वंश्यानुचरितानि च उपरि यथश्च ये लोका भूमेर्मित्रात्मजासते तेषां संस्था प्रमाणं च भूलोकस्य च वर्णय तिर्यं मानुषदेवानां सरीसृपपदत्रिणां वदनस्सर्गसंव्यूहं गार्भस्वेतद्युजोद्भिदां गुणावतारैर्विश्वस्य सर्गस्थित्यप्ययाश्रयं सृजत श्रीनिवासस्य व्याजक्ष्वोदारविक्रमम् वर्णाश्रमविभागाश्च रूपशील स्वभावत ऋषीणां जन्मकर्मादि वेदस्य च विकर्षणम् यज्ञस्य च विधानानि योगस्य च पथप्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत्स्मृतम् पाखण्डपथवैषम्यं प्रतिलोमनिवेशनं जीवस्य गतयो याश्च यावतीर्गुणकर्मजा धर्मार्थकाममोक्षाणां निमित्तान्यविरोधद वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं प्रथ श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयवसंस्थितिम् दानस्य तपसोऽपि यच्चेष्टा पूर्तयो फलं प्रवासस्थस्य यो धर्मो यश्च पुंस उतापदे येन वा भगवास्तुष्ये धर्मयो निर्जनार्दन सम्प्रसीदति वा येषां ये ददाख्या हि चानघ अनुव्रतानां शिष्याणां
पुत्राणां च द्विजोत्तम अनापृष्टमभिब्रूयुर्गुरवो दीनवत्सलाः तत्त्वानां भगवंस्तेषा कदिधा प्रतिसङ्क्रम तत्रेमं क उपासीरन् कौस्विदनुशेरते पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तत् गुरुशिष्यप्रयोजनम् निमित्तानि च तस्येह प्रोक्तान्यनघा सूरिभिः स्वतो ज्ञानं कुतः पुंसा भक्तिर्वैराग्यमेव वा एतान्मे पृच्छद प्रश्नान् हरे कर्म विवित्सया ब्रूहि मे त्यस्य मित्रत्वादजया नष्टचक्षुष सर्वे वेदाश्च यज्ञाश्च तपोदानानि जानघ जीवाभयप्रदानस्य न कुरु वीरन् कलामपि श्रीशुक उवाच स इत्थमापृष्टपुराणकल्प कुरु प्रधानेन मुनिप्रधान प्रवृद्धहर्षो भगवत्कथाया संचोदितस्तं प्रहसन्निवाह इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे सप्तमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द